नमस्कारम्। अद्य अहं भवद्भ्यः आत्मपरिचयविषये दिनचर्याविषये संस्कृतभाषया कथयिष्यामि। प्रथमं स्वपरिचय। मम नाम रफीक अस्ति। अहं शिक्षणशास्त्रमहाविद्यालये पठामि। मम विद्यालये नाम NH पटेल शिक्षणशास्त्रीयविद्यालये अस्मि। मम पितुः नाम श्रीमान् महबूब भाई अस्ति। मम मातुः नाम श्रीमती नसीबा बेन अस्मि। मम भ्रातुः नाम हमीद भाई अस्ति। मम अग्रजा भगिनी नाम आरिफा बानु अस्ति। अहं वैराखाळीनगरं निवसामि। अहं भारतीय अस्मि। मम मित्रस्य नाम अयाज कैफ चरुहुल अस्ति। मम जन्मस्थानं वैराखाळीनगर अस्ति। शैक्षणिकदृष्ट्या मया स्नातकोपाधि NH पटेल आनंद महाविद्यालये उपार्जिता। अहं परिचारिका शिक्षक भवितुम् इच्छामि। स्वदिनचर्या कथन। मम नाम रफीकः। अहं प्रतिदिनं 6 वादने उत्थिष्यामि। अहं सपादः 6 वादने दन्तधावनं स्नानं च करोमि। अहं प्रतिदिनं नमञ्जं समर्पयामि। अहं 7 वादने अल्पाहारं करोमि। अनन्तरं वृत्तपत्रं पठामि। अहं 9 वादने महाविद्यालये बस्याने गच्छामि। महाविद्यालये अहं प्रार्थनासभासु सम्मिलित अस्मि। अनन्तरं विविधान् विषयान् पठामि। 2 वादने भोजनं करोमि। सायंकाले 7 वादने अहं गृहम् आगच्छामि। रात्रेण 8 वादने भोजनं करोमि। अनन्तरं मित्रसह वार्तालापं करोमि। अहं रात्रे 10 वादने शयनं करोमि। अस्तु।